ममो वचस्य निषत्ताम सन्निधिं मानसः। चिरात् स्वगृहम् आगतः कश्चित् यथा आनन्दम् अनुभवति तथा कश्चन आनन्दविशेषः मया अनुभूयते। भाग्यमित्रस्य सुहृदानां दर्शनेन प्रसन्नं मे अन्तरङ्गम्। एतादृशस्य भाग्यविशेषस्य कल्पयितारः भवन्ति अस्माकं ज्येष्ठसुहृद्वर्याः विद्वद्वरेण्याः अस्य संस्थानस्य निदेशकाः आचार्यः नीलकण्ठवर्याः मम अन्यो सुहृदौ उपनिदेशकौ अन्ये च अत्रत्याः कर्मचारिणः सर्वेषाम् अहम् आदरणीयं प्रथमं प्रकटयामि। अत्र कदाचित् हैदराबाद् नगरे बहुवर्षाणि यावत् त्रीणि चत्वारि वर्षाणि यावत् कार्यं कर्तुं कश्चित् अवसरः प्राप्तः। अधुना राज्यं परिवर्तितं, पूर्वम् आन्ध्रदेशः, इदानीम् आन्ध्रभाषायाः अपि तेलङ्गाणादेशः, नामान्तरेण तस्य परिचयः। पुरा यत्र स्रोतः पुलिनम् अधुना, अतः पुरा पुलिनम् अधुना स्रोतः, पुरा पुलिनमासीत् अधुना स्रोतः सम्पन्नम्। तस्मात् एतादृशस्य भाग्यविशेषस्य दर्शनं अद्य मे प्राप्तमिति प्रसन्नं मे मनः। अत्र अद्य गोष्ठ्याः विषयः कश्चित् निर्दिष्टः। संस्कृत अकाडेमी संस्थया यानि प्रकाशनानि सम्पादितानि तेषां विषये, तेषां वैशिष्ट्यविषये काचिदत्र दिनद्वयात्मिका गोष्ठी भविष्यति, भवता आगन्तव्यमिति निर्दिष्टम् आदिष्टञ्च। सत्यम् उच्यते यथा शास्त्रकारेण उच्यते, ते एव पदसङ्घातात् ता एव अर्थविभूतयः। तथापि किञ्चित् पुनः यदा रसचर्वणं क्रियते, नवः कश्चित् रसः पुनः उत्पद्यते। कालिदासस्य कृतयः न परिवर्तिताः, कालिदासेन रचिताः पङ्क्तयः ताः एव भवन्ति, पुनः पुनः पठ्यन्ते, पुनः पुनः नवः रसः उत्पद्यते। तथा प्राचीनानाम् आचार्याणां वचसां तादृशी काचित् वचस्सु तादृशी काचित् शक्तिर्भवति यत्र रसः न कदापि परिपूर्णता नेति, रसः सर्वदैव स्फुरति। तस्मात् तद्दृष्ट्या संस्कृतपरिषदः या सेवा, सारस्वतसेवा सप्ततिवर्षेभ्यः अत्र प्रवर्तिता वर्तते, तस्याः सेवायाः फलरूपेण यानि प्रकाशनानि, ये ग्रन्थाः अत्र उपस्थापिताः, तेषां विषये चर्चेयम् अत्यन्तं सफला प्रेरणास्पदा इति अहं मन्ये। मम गुरुचरणानाम् अशीतिवर्षसन्दर्भे कश्चन महान् उत्सवः अस्माभिः शिष्यैः समाचरितः। स्मरामि अहं तस्मिन् दिने प्रातः मङ्गलहोमानन्तरं तेषां जीवनचरितम् अधिकृत्य किञ्चित् चित्रं दर्शितम्। एते तत्र उपस्थिताः आसन्, कार्यक्रमसम्पन्नः ते सन्तुष्टाः सर्वे, भावचित्राणि दर्शितानि। तदनन्तरं मध्याह्ने तेषां कृतिविषये काचित् चर्चा गोष्ठी आसीत्। यदा तेषां तैः रचितानां ग्रन्थानां विषये गोष्ठी आसीत्, ते तत्र उपस्थिताः ससन्तोषं भागं गृहीतवन्तः। विद्वांसः कथं गुणान् वा दोषान् वा प्रकाशयन्ति इत्यत्र तेषां विचिकित्सा आसीत्, जिज्ञासा आसीत्, महान् उत्साहः आसीत्। सायङ्काले तेषां ते उक्तवन्तश्च, यदा मद्विषये भवन्तः किमपि उक्तवन्तः तदानीं मम महान् आनन्दः नासीत्, मम कृतीनां विषये भवन्तः यथा उक्तवन्तः मम महान् आनन्दः। अतः
अतः आचार्यचरितं न वक्तव्यम् आचार्यकृतिचरितं वक्तव्यम् एवं विश्वस्य अतः आचार्यपरम्परायाः पूजानाम तेषां कृतीनां विषये चर्चा एव आचार्यपरम्परायाः पूजा इत्यहं चिन्तयामि तद्दृष्ट्या चतुःपञ्चाशदुत्तरनवदशशतकात् आरभ्य इयं संस्था याः कृतिः प्राकाशयत् तत्र एका आचार्यपरम्परा वर्तते तत्र पूर्वाचार्याः ये आसन् ये च उस्मानियाविश्वविद्यालयसंस्कृतविभागस्यापि अध्यक्षाः आसन् अतः तयोः अनयोः सम्बन्धः सर्वदैव आसीत् आर्यन्द्रशर्माणः तदनन्तरं गोपालरेड्डिमहाभागाः आचार्यरामचन्द्रुडुमहाभागाः घटाधिकग्रन्थकर्तारः अनन्तरं नरसिंहाचार्यः एवं महान्तः विद्वांसः इमां परम्पराम् अलङ्कृतं तस्यां परम्परायां कदाचित् किञ्चित् कालं सेवां कर्तुं ममापि अवसरः प्राप्तः अधुना वर्तन्ते आचार्यनीलकण्ठमहोदय अत्र यदा वयम् आचार्यपरम्परां स्मरामः तदानीं कदाचित् आत्मनि तत्र आत्मनि प्रत्ययः न्यूनः जायते एव एतस्यां परम्परायां या आकाङ्क्षा भवति या दृष्टिर्भवति तां दृष्टिमहं कथं वा चरेयं तां दृष्टिं कथं परिपालयेयं तद्वैभवं कथम् अग्रे नयेयम् इति कदाचित् भवति मनसि शङ्का तथापि दायित्वमपि वर्तते तथा च एतादृशानाम् आचार्याणाम् अत्र तपस्या भूमिरियम् अत्र स्थित्वा अस्माभिः किं कार्यम् इति कर्तव्यमपि इयं परम्परा उपदिशति तद्दृष्ट्या अस्माकं प्राचीनाचार्याणां यत् कार्यं ग्रन्थप्रकाशनकार्यं तस्य वैशिष्ट्यस्य अवलोकनम् एतत् महत्त्वपूर्णं कार्यं भवति संस्थायाः अहं सर्वदा कथयामि एकं टर्निङ्ग् पायिण्ट् इत्युच्यते अयं कालः सम्प्राप्तः सप्ततिवर्षेभ्यः काचित् संस्था प्रवर्तते ततः पश्चात् यदि परिवर्तिते युगे स्वात्मनः पुनः प्रतिष्ठां न करोति यथा देवालयेषु प्रतिद्वादशवर्षाणि पुनः प्रतिष्ठा भवति शक्त्याधानं क्रियते तथा पुनः प्रतिष्ठापनम् अनेन रूपेण करणीयम् तस्मात् न केवलम् आत्मकृतानां कार्याणां विमर्शः अग्रे करणीयानां कर्तव्यानां च सम्यक् अनुसन्धानमपि कर्तव्यं भवति अन्यथा संस्थाः कालबाधिताः भवन्ति संस्थानां कालबाधो न स्यात् कालबाधितत्वं न स्यात् सो वै ऐ एम् टेलिङ्ग् दिस् सिचुवेशन् आफ् 1954 अण्ड् सिचुवेशन् आफ् 2021 ईस् टोटलि डिफ़रेण्ट् संस्कृत अकाडम्याः प्रतिष्ठापनकाले या स्थितिः आसीत् प्रायशः आभारतं यदि पश्यामः वेन् ऐ केम् हियर् ऐ जस्ट् हेड् ए लुक् बिकास् ऐ वास् आल्सो वेरि यङ्ग् अण्ड् ऐ डिड् नाट् हेव् एनी ऐडिया अबौट् यदा अहम् आगतः मया ततःपूर्वं पि एच् डि शोधकार्यं समाप्य आगतः परन्तु तावता शोधसंस्थानस्य दायित्वम् ओढुं यावत् सामर्थ्यम् अपेक्षितमासीत् तावत् सामर्थ्यं नासीत् तदानीं प्रथमं कार्यं मया किं कृतम् अन्येषाम् उपदेशेन महतां रामचन्द्रमहोदयानां सविधे मया गतम् अत्रत्यानां महतां गृहं गतं किं कार्यं मया इति तैः सह संलापः कृतः तैः यदुपदिष्टं तत्र अंशान् गृहीत्वा पुनश्च राष्ट्रस्तरे किम् अपेक्षितम् अस्माकं संस्थां प्रति अन्येषां धारणा का वर्तते किम् अपेक्षन्ते समाजः किम् अपेक्षते अन्यसंस्थाः किम् अपेक्षन्ते राष्ट्रस्तरे विद्वांसः किम् अपेक्षन्ते इत्यादिकम् आलोड्य यदा चिन्तनमारब्धं तत्र अंशद्वयं स्फुरितम् अस्याः संस्थायाः प्रकाशनानां विषये मयैव ज्ञातव्यमस्ति इति मया ज्ञातं तथा प्रथमम् एकम् प्रोजेक्ट् स्वीकृतं यथा
डॉक्टर वरलक्ष्मी अत्र उक्तवती डिस्क्रिप्टिव कैटलॉग ऑफ द पब्लिकेशन ऑफ दिस इंस्टीट्यूशन एक प्रोजेक्ट स्टेट सायं कार्यं कृतवती तद्वारा अस्या संस्थायाः यानि प्रकाशनानि आसन् प्रत्यहं उपविश्यहं घण्टाद्वयं तदर्थं तत् पुस्तकम् उद्घाट्य किमस्ति कथं कृतमस्ति इति मया एकं स्वयं तस्य अंशाः नोट्स् तदानीं कृतं स्वाध्यायार्थं न तु पुरोपदेशार्थम् एवञ्च स्वाध्यायः कश्चित् कृतः सर्वेषां ग्रन्थानाम् एकवारम् अवलोकनं कृतम् तेन कारणेनैव तदनन्तरम् एतत् अल्पः नाम सर्वेषाम् उपकारार्थम् एषः ग्रन्थः तदानीं प्रकाशितः आसीत् तत्र मया तदानीं आभारतं प्रायशः स्वातन्त्र्यपूर्वकालादारभ्य स्वातन्त्र्योत्तरपर्यन्तं कीदृशप्रकाशनानि आसन् कीदृशग्रन्थानां विषये आग्रहः आसीत् इत्यादिकं मया अवलोकितम् इफ् यु लुक् एट् द एण्टैर् इण्डियन् सिनारियो काश्मीर् काश्मीरदेशानारभ्य केरळपर्यन्तं ग्रन्थमालापरम्पराः आसन् वेरि big institutions who published series of works. They are still idanimapi tesham grantha grantha parampara taha grantha malaha atyanta upakarinyah bhavanti tadashah maya drishtah asti. Yatha Kashmir Oriental series, Hoshiarpur samsthayah granthah, Kurukshetra Vishwavidyalayasya, tadanantaram Jaipure राजस्थान तत्र एका संस्था आसीत् तदनन्तरं बरोडा ओरियण्टल् इन्स्टिट्यूशन् मैसूर् ओरियण्टल् इन्स्टिट्यूशन् पुणे भण्डार्कर् इन्स्टिट्यूशन् कल्कत्तायां मुम्बय्यां च एशियाटिक् सोसैटीस् मध्यप्रियां ओरियण्टल् ग्रन्थालयः पाण्डिचेरी मध्ये फ्रेञ्च् इन्स्टिट्यूट् त्रिवाङ्कूर् मध्ये तत्रत्य संस्थानां महत् कार्यम् एवं त्रिवेण्कूर् संस्थातः तदनन्तरं केरळेषु त्रिपुणत्र तत्र त्रिपुणत्रयाधीश्वरस्य तत्रस्य संस्थायाः एवम् आभारतं वयं पश्यामः प्रतिष्ठितानां संस्थानां ग्रन्थमालाः दृश्यन्ते एवं निजी प्रैवेट् संस्थाभ्यः अपि प्रकाशनानि मठेभ्यः बहूनां मठानां तत्र याः संस्थाः आसन् तत् तद्वारा अपि प्रकाशनानि जायन्ते स्म परन्तु वाट् इस् द स्पेशालिटि आफ् दिस् इन्स्टिट्यूट् मध्यभारतं हैदराबाद् नगरे तस्मिन् काले विदुषां राजाश्रयः नासीत् अन्यत्र इङ्ग्लिश् ब्रिटिश् जनानां यत्र यत्र साम्राज्यमासीत् तत्र ओरियण्टल् स्टडीस् इत्यस्य प्रोत्साहनमासीत् परन्तु हैदराबाद् क्षेत्रे तादृश अवसरः न प्राप्तः तथापि विद्वांसः अत्र विद्यापरम्परां कथम् अनुवर्तितवन्तः इत्येव महदाश्चर्यं यद्यपि वयम् आन्ध्रदेशे सागरतीरं गच्छामः तर्हि महती परम्परा वेदपरम्परा शास्त्रपरम्परा अनुवर्तिता परन्तु यत्र देश राजानुकूल्यं नासीत् तस्मिन् क्षेत्रेपि जनाः कथं विद्यां रक्षितवन्तः तत्र संस्थाः नासन् स्वातन्त्र्योत्तरकाले स्वातन्त्र्यप्राप्तिसमनन्तरम् अत्रत्यानां विदुषां प्रयासेन एतादृशी काचित् संस्था आरब्धा यत्र प्रकाशनदृष्ट्या एव अत्र अपेक्षितानां ग्रन्थानां प्रकाशनदृष्ट्या एव एषा संस्था आरब्धा सो अत्र यदि पश्यामः कदाचित् प्रकाशनानां मध्ये नीड् आफ् द डे इति प्रकाशनं किञ्चित् भवति नीड् आफ् द डे पब्लिकेशन् इति एकं केटगरी भवति नीड् आफ् द डिसिप्लिन् एतत् अद्य अपेक्षितं न स्यात् परन्तु एतत् विद्याक्षेत्रस्य एतत् अयं विशेषः ग्रन्थविशेषः इति तत् प्रकाशनीयं भवति कदाचित् नीड् आफ् द एज् अस्य युगस्य उपलब्धिः अद्य केनापि न पठितं स्यात् यथा उत्तररामचरितकारेण उच्यते बहुभूतेन उच्यते आलोक्यं निरवधि विपुलाचि पृथ्वी अद्य केनापि अयं ग्रन्थः कदाचित् सम्पादकं विहाय कोऽप्यन्यः कदाचित् न पठेदपि तादृशाः अपि ग्रन्थाः सन्ति अधुनापि अपूर्णं प्रथमाक्षरमारभ्य अन्तिमाक्षरपर्यन्तं केवलं सम्पादकः पठितवान् कदाचित् सम्पादकोऽपि न पठितवान्
कदाचित् सम्पादकोऽपि न पठितवान्, वस्तुतः तत्र संशोधकः यः आसीत्, यः लिपिकः, यः लिपिं सम्पादितवान्, यः मुद्रादोषान् निवारितवान् स एव पठितवान्। एषा स्थितिरस्ति। परन्तु स ग्रन्थः प्रकाशनीयः। किमर्थं प्रकाशनीयः? आलोक्यं निरवधि विपुलाचिप्रति विद्या रक्षणीया। विद्या कदाचित् शिष्यरूपेण रक्षणीया, कदाचित् प्रकाशनरूपेण, अन्यथा विद्याकलासः भवति। यदा मुद्रणतन्त्रज्ञानम् आगतं, तत् मुद्रणतन्त्रज्ञानं स्वीकृत्य ग्रन्थानां रक्षणद्वारा विद्यायाः संरक्षणम् इति तस्य वैशिष्ट्यं ज्ञात्वा कदाचित् ग्रन्थः प्रकाशितः। तस्मात् नीड् आफ् द डे, नीड् आफ् द डिसिप्लिन्, नीड् आफ् द एज् यद्यपि अपेक्षितं, युगानुकूल युगस्य कृते अपेक्षितं। यतः तदुच्यते मया बीजरक्षा इति, बीजरक्षाकार्यं। कृषिकः यथा आगामिदिनेषु यदा च कृषिकार्यार्थं कृषिकर्मणि अपेक्षितानां बीजानां संरक्षणम् अधुना करिष्यति, तानि बीजानि यदा कालः प्राप्तः, वृष्टिकालः प्राप्तः, तदानीं तस्य तेषां वपनं करोति, सृष्टिकार्ये कृषिकार्ये प्रयोगं करोति। तस्मात् तद्दृष्ट्या बीजरक्षाकार्यं करणीयमेव। एतत् सर्वदा कदाचित् मम ऐ ए एस् आफीसर् तैः सह संवादः भवति मम, तत् वै आर् डूयिङ्ग् दिस्? ऐ सेड् फार् युवर् ग्राण्ड् चिल्ड्रन् वि आर् डूयिङ्ग् दिस्। मया उक्तम् एकस्य ऐ ए एस् आफीसर् सन्ति, सर् वै आर् डूयिङ्ग् दिस्? ऐ टोल्ड् हर्, मेडम् ऐ एम् डूयिङ्ग् दिस् टु प्रोटेक्ट् द इण्ट्रेस्ट् आफ़् युवर् ग्राण्ड् चिल्ड्रन्। एवं वा? यस् इति उक्तवान्। पूर्वस् यत्र बहुदूरं नास्ति, मिता रघुलोचन् इति ऐ ए एस् आफीसर् इदानीं आन्ध्र महाराष्ट्रेषु अस्ति, श्रीवास् रूसा ग्राण्ड् आफीसर्, मया विंशतिकोटिधनं दातव्यमिति प्रस्तावः कृतः आसीत्। तावदपि सर् वेस्ट् आफ् मनी, वै आर् डूयिङ्ग् दिस्? ऐ सेड् दिस् इस् फर्, सा विंशतिकोटिधनं किमपि अनुक्त्वा सैन् कृत्वा दत्तवती। उत्तरं कदाचित् एतादृशं भवति। तत्र एवं ग्रन्थानां वयम् आकलनं कुर्मः, तर्हि वयं नीड् आफ़् द डे, नीड् आफ़् द एज्, नीड् आफ़् द डिसिप्लिन् इति वयं पश्यामः। तस्मिन् काले पञ्चाशत् वर्षाणि यावत् अनया संस्थया एवं दृष्ट्या विचारं कृत्वा एतादृशाः त्रिविधाः अपि ग्रन्थाः प्रकाशिताः सन्ति, त्रिविधाः अपि ग्रन्थाः। यथा सामान्यजनानपि आङ्ग्लभाषया, तेलुगुभाषया अनुवादसहिताः ग्रन्थाः अपेक्षिताः भवन्ति। तेलुगु कुल माट्लाडोच्चु, माट्लाडि अटे विद्वांसులు ఎక్కడ ఉన్నారో అక్కడ తెలుగులో మాట్లాడలేను. శ్రీరామ్ శర్మ సంకల్పస్తుంది, తేషాం పురస్తాదహం కథం తెలుగు భాష ఆత్మానం వ్యాపారయిత్వా తదనంతరం దోషాన్ ఉద్ఘాట కిమర్థం ముఖబంధం కురియా. తత్ర సంస్థాయాః వైశిష్ట్యం కథం జాయతే ఇత్యుక్తే దానిం మయా జ్ఞాతం, యదా ఏతేషాం ప్రకాశనానాం అవలోకనం కృతం తదానిం మయా జ్ఞాతం. यथा विद्यालयानां लक्षणं छात्रैरुपाध्यायः इति भवति, छात्रैरुपाध्यायः, छात्रैः विद्यालयः, इत्थम्भूतलक्षणे तृतीया इति किञ्चित् सूत्रमस्ति पाणिनीयं। छात्रज्ञाप्य उपाध्यायत्वानयम्, अयम् उपाध्यायः इति कथं ज्ञायते? तच्छात्राः ज्ञापयन्ति, अन्यथा उपाध्यायः, उपाध्यायस्यापि एकमेव मुखं, हस्तद्वयं, पादद्वयम्, एकमुदरं, द्वे नेत्रे, सर्वं समानं। परन्तु अयम् उपाध्यायः इति कथं ज्ञायते? छात्राः सन्ति चेत्। इयं शोधसंस्था इति कथं ज्ञायते? प्रकाशनानि सन्ति इति। यत्र उत्तमानि प्रकाशनानि भवन्ति तथैव इयं शोधसंस्था भवति, अन्यथा इट् विल् बि रेकग्नैस्ड् एस् ए प्रिण्टिङ्ग् प्रेस्। प्रिण्टिङ्ग् मुद्रणसंस्थायाः शोधसंस्थायाः अस्ति वैशिष्ट्यं। वि डोण्ट् रेकग्नैस् प्रिण्टिङ्ग् हौसस्, दे आर् प्रिण्टिङ्ग् हौसस्, वि रेकग्नैस् रिसर्च् इन्स्टिट्यूशन्स्, तत् क्रेडिट् गोस् टु रिसर्च् इन्स्टिट्यूट्स्। यद्यपि
उस्मानिया विश्वविद्यालयस्य वैभवम् अत्र संस्कृत विभागः अत्यन्तं विलक्षणः विशिष्टः इति कथम् उच्यते तत् भवनं दृष्टोपि कथ्यते भवनम् अत्यन्तं सुन्दरम् अस्ति परन्तु तत्रत्यानाम् आचार्याणां तपस्यायाः फलं दृष्ट्वा वयं कथयामः यत् अयं विभागः अत्यन्तं विलक्षणः इति तथा इट् इस् नाट् प्रिण्टिङ्ग् प्रेस् इट् इस् नाट् ए फैक्ट्री ऑफ प्रोडक्शन अतः जनाः नावगच्छन्ति यदा हम कदा एषः प्रश्नः मया ज्ञातः इत्युक्ते यदा अधिकारिषु वयं गच्छामः ते चिन्तयन्ति यू आर् जस्ट् प्रिण्टिङ्ग् ऐ टोल्ड् देम् वी आर् नाट् प्रिण्टिङ्ग् वी आर् पब्लिशिङ्ग् ऐ एम् दे डोण्ट् सी एनी डिफरेन्स् इन् पब्लिकेशन् अण्ड् प्रिण्टिङ्ग् दे डोण्ट् सी द पब्लिक् द एफर्ट्स् टेकन् बै द स्कालर्स् फार् पब्लिकेशन् efforts taken by the printing press, they don't see any difference. We have to tell them, this is not publication, this is not printing. Ataha, ayam dhedha asmabhi jnapaniha. Tata katham jnapate, yatha chhatri rupadhyayaha bhavati, tatha prakashana yuhu shodha samsthanam bhavati. Prakashana guna jnapya shodha samsthattam kinchit apachit. तादृशं शोधसंस्थात्वम् अस्याः संस्थायाः तदानीमेव आसीत् एतत् शोधसंस्थानं यद्यपि राष्ट्रीयसंस्कृतसंस्थानेन मानितं परन्तु ततः पूर्वमेव इयं संस्था शोधसंस्थात्वेन प्रसिद्धा आसीत् केवलं राष्ट्रीयसंस्कृतसंस्थानेन एकं शीर्षकं दत्तं राष्ट्रीयसंस्कृतसंस्थान् डिड् नाट् क्रियेट् दिस् इट् ईस् क्रियेटेड् बै द स्कालर्स् आफ़् हैदराबाद् एण्ड् रामचन्द्रमहाभागैः एषा संस्था कृता आर्येन्द्रमहाभागैः एषा संस्था कृता कमलामहाभागया एषा संस्था निर्मिता राष्ट्रीयसंस्कृतसंस्थानेन माणिता यु शुड् अण्डर्स्टाण्ड् वाट्स् हेप्निङ्ग् हियर् सो राष्ट्रीयसंस्कृतसंस्थानेन माणिता इयं संस्था एतैः एव संस्था आचार्यैः कृता निर्मिता च इयं संस्था अतः एतादृशसंस्थायां ये ग्रन्थाः समागताः तेषां तपसां फलम् इति मया अवलोकितं तत्र यदा अस्माभिः अवलोकितं लोकप्रियग्रन्थमाला काचित् भवति सामान्यजनानाम् अनुकूला काचित् ग्रन्थमाला भवति तदनन्तरं पाठानुकूला तत्र पठितॄणां सौकर्याय पाठयितॄणां च सौकर्यार्थं ये पाठानुकूलग्रन्थाः अपेक्षिताः तस्मिन् काले तादृशाः ग्रन्थाः प्रकाशिताः यथा उदाहरणं काशिकाग्रन्थस्य प्रकाशनं काशिकाग्रन्थस्य प्रकाशनं तादृश एवं साहित्यरत्नाकरस्य वृत्तरत्नाकरस्य एवञ्च पठितॄणां पाठयितॄणां सौकर्यार्थं ये ग्रन्थाः अपेक्षिताः अध्ययनपरम्परायां ये ग्रन्थाः सन्ति तादृशानां ग्रन्थानां प्रकाशनम् एकं कार्यम् लोकप्रियग्रन्थमाला तु यदा ट्रान्स्लेशन् इङ्ग्लिश् ट्रान्स्लेशन् आङ्ग्लभाषया ग्रन्थानां अनुवादसहितं प्रकाशनं यदस्ति तत्तु लोकप्रियग्रन्थमाला परन्तु यथा ये ग्रन्थाः सामान्य शोधकर्तॄणां शोधविद्वांसां कृते नोपलभ्यन्ते तादृशानां ग्रन्थानां मूलमातृकाभ्यः सङ्ग्रहणं कृत्वा सम्पादनं कृत्वापि अत्रत्यैः विद्वद्भिः ग्रन्थाः प्रकाशिताः शोधग्रन्थानां प्रकाशनम् अत्यन्तं कठिनं कार्यमिति अर्थद्वये अहं कथयामि तत्र आकृतद्वयमस्ति मम वचने एकम् आकृतं तस्य ग्रन्थस्य निर्माणकर्मणि अहोरात्रं या तपस्या अपेक्षिता सा तपस्या तत्तपः तावत् आचरणीयमेव तदस्ति तदनन्तरम् अर्थसाह्यं स्वीकृत्य यतः तत् प्रकाशनार्थं यदा वयं चिन्तयामः तस्य ग्रन्थस्य प्रकाशनेन अर्थव्यवस्था काचित् न भवति यतः कोऽपि तत् न क्रीणाति कोऽपि न क्रीणाति क्रीत्वा कोऽपि न पठति यतः तत्र केवलं शोधकानां तत्र उचित भवति शोधकाः एव तदपि तेपि शोधकाः सामान्यतः वृत्तिहीनाः भवन्ति इत्यतः तेषां कृते केवलं निर्देशकः स्वपक्षतः काम्प्लिमेण्ट् कापि इति कृत्वा ददाति ततः तत् सोपि चिन्तयति अत्र अन्तः ग्रन्थालये स्थापयित्वा किं करिष्यामि एतं ग्रन्थं
अहं काम्प्लिमेण्ट् इति कृत्वा दास्यामि चेत् तदगच्छति इति चिन्तयन्ति। एवं तत्र वित्तोपार्जनं तेन न भवति, संस्थायाः कोऽपि उपकारः अर्थोपकारः न भवति। तथापि ते ग्रन्थाः प्रकाशनीयाः किमर्थम् इत्युक्ते कर्तव्यत्वेन, एतदस्माकं कार्यं, बीजरक्षाकार्यम् इति यथा मया उक्तं, बीजरक्षाकार्यं शास्त्रबीजरक्षाबीजरक्षायै एतत् कार्यं करणीयमिति अनया संस्थया तादृशाः अपि ग्रन्थाः महता प्रयासेन अर्थव्यवस्थायाः अभावेपि तादृशाः ग्रन्थाः सम्पादिताः सन्ति। एतत् यदा मया ग्रन्थानां पट्टिका अवलोकिता, पुनः एकवारं दृष्टं, पट्टिका दृष्टा, तत्र वस्तुतः मया एकस्मिन् दिने मम यः एका घटना प्रवृत्ता तदानीं मम महद् आनन्दः सञ्जातः, तद्विषये अहं कथयामि। एकं दिनम् अनाहूतः अपि बेङ्गलूरुनगरे काञ्चित् सभां प्रविष्टः। गोखले इन्स्टिट्यूट् इति काचित् संस्था बेङ्गलूरुनगरे वर्तते, यत्र सायङ्काले सामान्यतः साहित्यविषयिणी गोष्ठी प्रचलति, यत्र विद्वांसः पुराणानि, भागवतानि, पुराणानि, हरिकथाः न श्रावयन्ति, यतः मन्दिरेषु तादृशग्रन्थानां प्रवचनादि सौलभ्यं वर्तते। अत एव कालिदासादीनां कृतीनां विषये अथवा महतां कवीनां नाटकानि अधिकृत्य, साहित्यमधिकृत्य सायङ्काले मूलग्रन्थं पुरस्कृत्यैव पाठनं करोति। पाठनं नाम प्रत्यक्षं पाठनं न भवति, परन्तु तद्विषये चर्चादिकं भवति, विद्वान् कश्चित् करोति। कस्मिंश्चित् दिने अहं सभां प्रविष्टः, एवमेव तत्र शतावधाने गणेशवर्यः तत्र सभायाः वक्ता आसीत्। सः हस्ते कं ग्रन्थं गृहीतवान् इति अहं न जानामि, सः क्षेमेन्द्रकृतिः अधिकृत्य प्रवचनानि सः ददाति स्म। क्षेमेन्द्रकृतिः एकां तत्रत्यानि पद्यानि उद्घाट्य पठित्वा अनन्तरं तानि पद्यानि विरमति स्म। अर्धघण्टानन्तरं तेन उक्तम्, अयं ग्रन्थः उस्मानियाविश्वविद्यालयस्थ संस्कृत अकाडम्या प्रकाशितः, तेन अहं बहु उक्तोऽस्मि, अत्र एतानि पद्यानि वयं पठितुम् अस्माकं कश्चन अवसरः प्राप्तः इति तेन उक्तम्। अहं भूय आसम्, अहं सोपिमान् न दृष्टवान्, अहमपि तन्न दृष्टवान्। एवं परोक्षे जनाः स्तुवन्ति इति विशेषः, प्रत्यक्षे स्तुवन्ति इति को विशेषः, अप्रत्यक्षे परोक्षे स्थाने बेङ्गलूरुनगरे कश्चित् विद्वान्, एतत् अत्यन्तं विशिष्टं प्रकाशनमस्ति, येन मम कश्चित् अवसरः प्राप्तः काव्यानि अध्येतुं, क्षेमेन्द्रकाव्यानि अध्येतुं मम अवसरः प्राप्तः इति तद्विषये सः प्रकाशनविषये उक्तम्। एवम् अस्य काशिकाविषये मल्हार अरविन्दमल्हारकुलकर्णीमहोदयः अधुना ऐ ऐ टि हैदराबाद् नगरे ऐ ऐ टि मध्ये सः कार्यवृत्तः अस्ति, वैयाकरणः, काशिकायाः ई संस्करणं सः आनीतवान् अस्ति, तस्य बहवः शिष्याः काशिकाविषये कार्यं कुर्वन्ति। तत्र विशिष्य सः अस्याः संस्थायाः प्रकाशनं स्वीकृत्य प्रतिपदम् उल्लिख्य कुत्र कुत्र कथं के पाठभेदाः अत्र सम्पादिताः सन्ति तेषां वैशिष्ट्यमिति एकं शोधपत्रमपि प्रकाशितवान् अस्ति, तद् विशिष्टं शोधपत्रम् अधुना उपलभ्यते, पुनः सः तत् स्वग्रन्थे तत् सर्वं योजितवान् अस्ति। तस्मात् एवं विद्वांसः दूरे विद्यमानाः अपि, सागरतीरेषु विद्यमानाः, अन्यदेशेषु विद्यमानाः अपि एतस्याः एतस्याः संस्थायाः ग्रन्थान् आश्रित्य स्वाध्यायप्रवचनादिकं कुर्वन्ति इति अस्य वैशिष्ट्यम्। लक्षशः जनाः पठन्ति वृत्तपत्रं, द्वितीयदिने तत् वृत्तपत्रं कोऽपि न पठति, द्वितीयेभ्यः तत् कुत्र गच्छति इति वयं न जानन्ति, तृतीयेभ्यः कुत्र गच्छति इत्युक्ते वीथ्यां कश्चित् आगच्छति, तोलनं कृत्वा नयति। संस्कृत अकाडम्याः प्रकाशनानि एतादृशानि भवन्ति, विद्वांसः एकः विद्वानपि अद्य अधुना न भवेरन् शताधिकाः जनाः काशिकां पठितुं, परन्तु दशमा विद्वांसः यदि काशिकां पठन्ति सार्थकं प्रकाशनं, सार्थकं प्रकाशनं, स विद्यापरम्परा रक्षिता इति अस्य वैशिष्ट्यमिति अहं विभाये। अहं वस्तुतः अत्र भवन्तः सर्वे विद्वांसः ग्रन्थान् अधिकृत्य, ग्रन्थानां वैशिष्ट्यमधिकृत्य अत्र भाषणं कुर्वन्ति एव, मया तत्र केचन ग्रन्थाः अवलोकिताः, यथा
संस्कृत कविजीवितम् इति भागद्वयेन प्रकाशितं किञ्चित् प्रकाशनं भागद्वयेन प्रकाशितमस्ति संस्कृत कविजीवितम् अद्भुतम् अद्भुतोऽयं ग्रन्थः किमर्थमित्युक्ते प्रायशः अस्य प्रदेशस्य अन्यत्र अन्यतः अपि संस्कृतकवीनां विषये अत्यन्तं लघुविवरणिका वर्तते परन्तु अत्यपूर्वा च वर्तते तत् गृहीत्वा शोधकाः तत् किं भवति कदाचित् संशोधकानाम् एकः बिन्दुः अपेक्षितः तदनन्तरं ते गच्छन्ति परन्तु सः बिन्दुः कुत्र उपलभ्यते इति न ज्ञायते अतः संस्कृतकविजीवितम् इति बिन्दुरूपेण गृहीत्वा ततः अग्रे बहूनि शोधकार्याणि भवितुमर्हन्ति तत् मया अवलोकितं तत् द्वारमिव संस्कृतसाहित्य आसक्तानां शोधकानां द्वारमिव तद् उद्घाटितं भवति तत् प्रविश्य स्वतः एव अन्ये विद्वांसः शोधकाः कार्यं कर्तुं प्रभवन्ति तादृशोऽयं ग्रन्थः यथा मया उक्तं मया काचन चेष्टा कृता वस्तुतः मम चेष्टा नासीत् अहं साहित्यिकः नासं कदापि साहित्यं मया पठितं परन्तु कदापि साहित्यशास्त्रं शास्त्रत्वेन न पठितम् तस्मात् हेतोः मम स्थाने व्यापारः कश्चिदासीत् क्षेमेन्द्रलघुकृतीनां सम्पादनकाले तत्र प्रवृत्तः यतः सा कृतिः अर्थे तस्याः कृतेः सम्पादनं पूर्वं कृतमासीत् पुनः द्वितीयसंस्करणं कमलामहाभागया आरब्धमासीत् मध्ये तस्याः दिवङ्गमनकारणेन मया तत् कार्यं स्वीकृतं तत् कार्यं परिपूर्णं सम्पादितं तस्मिन् काले मम सः विशिष्टः अनुभवः साहित्यक्षेत्रे मया प्रविष्टं सो वाट् वि डिड् इस् अप् टु डे तद्दिनपर्यन्तं भवन्तः अधुनापि द्रष्टुं शक्नुवन्ति 2015 अपि नास्ति 2007-8-9 मध्ये प्रायशः दश पञ्चदशवर्षेभ्यः प्राक् 2008 तस्मिन् काले तावत्पर्यन्तं तदानीमेव इण्टर्नेट् सौलभ्यम् आरब्धमासीत् तावत्पर्यन्तं क्षेमेन्द्रस्य कृतिः अधिकृत्य कति वा ग्रन्थाः समग्रे प्रपञ्चे शोधग्रन्थाः निर्मिताः तेषां समेषां विवरणं तत्र प्राप्तम् इट्स् वेरि अप् टु डेट् बिब्लियोग्रफी आन् क्षेमेन्द्र किमर्थं कथयामि शोधकस्य शोधसंस्थानस्य का दृष्टिः भवेत् सः एकः शोधच्छात्रः यथा कार्यं करोति तथा न कुर्यात् दशशोधच्छात्राणां कृते सामग्री यथा उपलब्धा तथा अस्माकं कार्यं शोधसंस्थानस्य कार्यं किं भवति न तु एकस्य शोधच्छात्रस्य यादृशं कार्यं तादृशं कार्यम् अस्माकं न दशशोधच्छात्राः अनेन कार्यं कुर्युः अने अत्र सामग्रीं प्राप्नुयुः तादृशं कार्यं शोधसंस्थानस्य भवति तद्दृष्ट्या तत्र कश्चित् अनुभवः मम प्राप्तः अप् टु डेट् विद्योग्रफि विद्यते तत्पूर्वं यत्सर्वं कृतमासीत् तदुपरि पुनः यत्र यत्र क्षेमेन्द्रग्रन्थाः तत्तत्रोत्तरं प्रकाशिताः तेषां सर्वेषां सङ्कलनपूर्वकं पुनः पाठभेदसम्पादितः तत्र पाठभेदाः बहवः न प्राप्ताः परन्तु शमस्तु समानः कृतः सः शमः करणीयः एव अधुना दिनद्वयात् प्राक् सरोजाभाटे महाभागः दूरभाषां कृतवती डाक्टर् सरोजाभाटे प्रोफेसर् सरोजाभाटे सः उक्तवती ऐ नीड् युवर् हेल्प् प्रोफेसर् वर्केडि वाट् इस् देट् सो ऐ वाण्ट् टु कलेक्ट् द मेनुस्क्रिप्ट्स् आफ़् अष्टाध्यायी एण्ड् ऐ एम् नो एडिटिङ्ग् अष्टाध्यायी ऐ टोल्ड् आर् यु एडिटिङ्ग् अष्टाध्यायी यस् अष्टाध्यायी तावत् बहु प्रसिद्धपाठाः प्रपञ्चे सर्वे जानन्ति सर्वत्र प्रकाशितं किम् अधुना कर्तव्यमस्ति सः उक्तवती देर् आर् एन् नम्बर् आफ़् रीडिङ्ग्स् इन् डिफ़्रेण्ट् ट्रेडिशन्स् एण्ड् डिफ़्रेण्ट् प्लेसस् ऐ वाण्ट् टु सी एव्रिथिङ्ग् एस् टि जोषी महाभागैः बहुपूर्वम् उक्तम् आसीत् पञ्चाशत् वर्षेभ्यः प्राक् दिस् वर्क् ईस् एट् टु बि डन् सा उक्तवती अधुना तत् कार्यं मया क्रियमाणमस्ति अतः शोधकर्मणः सिद्धविषयेषु शोधकर्म इतः परं करणीयं नास्ति इति यः भावः सः भावः त्यक्तव्यः एव्रिथिङ्ग् इस् रेडि इतः परं तत्र शोधः करणीयः नास्ति इति नास्ति ईवन् एस्टाब्लिश्ड् फ्याक्ट्स् नीड् सेकेण्ड् चेक् ईवन् एस्टाब्लिश्ड् फ्याक्ट्स् सत्यं सिद्धमस्ति अष्टाध्यायी सिद्धा परन्तु अष्टाध्यायः पुनःसंस्करणम् अधुनापि अपेक्षते सो दिस् इस् हौ वि शुड् वर्क् एतद्दृष्ट्या एतस्य शोधसंस्थानस्य तादृशं कर्म भवतु इति अहम् आशासे तत्र विशिष्य
यथा लघुकृतीनां संग्रह कृतः त्रयाणां कवीनां लघुकृतयः संग्रहिताः सन्ति क्षेमेन्द्रस्य परन्तु बहूनां महाकवीनां लघुकृतयः नोपलभ्यन्ते तत्र तत्र प्रकाशिताः सन्ति महाकवीनां महाग्रन्थाः महाकाव्यानि महानाटकानि उपलभ्यन्ते परन्तु कदापि लघुकृतयः नोपलभ्यन्ते अर्थात् लघ्वीनां कृतीनां संग्रहणकार्यं पुनः आरब्धमिति अहं चिन्तयामि तत्कार्यम् एकं महते उपकाराय भवति लोकः उपकृतः भवति इति अहं चिन्तयामि पुनश्च लोकभाषासम्बन्धः संस्थानां भवति यदा लोकभाषासम्बन्धात् संस्थाः संस्कृतं दूरं गच्छति तर्हि केन पापमाचरितम् इत्युक्ते लोकभाषाभिज्ञैः जनैः पापं नाचरितं संस्कृतज्ञेन पापमाचरितं सिन् आफ् द संस्कृत स्कालर् इफ् संस्कृत इस् असोसिएटेड् फ्रम् द लोकल् लेङ्ग्वेजस् द सिन् गोस् टु संस्कृत स्कालर् इति मम महत् यतः अस्माभिः यदि यावत्पर्यन्तं आन्ध्रभाषायाः परिष्करणार्थं संस्कारार्थं संस्कृतज्ञेन प्रयासः करणीयः न तु आन्ध्रभाषाभिः तेषां दायित्वं नास्ति यथा आन्ध्रादिभाषाः लोकभाषाः संस्कृतं उपजीवन्ति संस्कृतम् उपजीव्य प्रवर्तन्ते तेषां पोषणम् अस्माकं कार्यं यथा बालः न खादति चेदपि माता न त्यजति खादयति न यदि तेलुगुलो एला चेप्तारु तल्लि पिल्लु తినలేకపోతే తల్లి తినిపిస్తుంది మాతా తెలిసి మదర్ విల్ నాట్ లీవ్ తథా సంస్కృతజ్ఞైః లోకభాషాః అవశ్యం పోషణీయా తదర్థం వి షుడ్ ట్రై ఫార్ గుడ్ ట్రాన్స్లేషన్ గుడ్ తెలుగు ట్రాన్స్లేషన్ ఫ్రమ్ సంస్కృతం ఇట్ ఈస్ కంటిన్యూస్ ప్రాసెస్ నెవర్ స్టాపింగ్ ప్రాజెక్ట్ ఏదో ఏక అస్మాకం అవశ్యం కరణీయమస్తి తృతీయం कोर्सेस् आन् हौ टु डू रिसर्च् हौ टु डू रिसर्च् इति एकः विषयः अस्ति तत् अन्ये कर्तुं न शक्नुवन्ति सो कोर्सेस् आन् हौ टु डू रिसर्च् कोर्सेस् आन् एस्टाब्लिश्ड् ईच् पब्लिकेशन् यू ब्रिङ्ग् प्लीस् हेव् ए टाक् आन् दट् एण्ड् गेट् इट् पब्लिश्ड् आन् यूट्यूब् प्रथमं पब्लिकेशन् अत्र एकं प्रकाशितं द्विरूपकोशसङ्ग्रहः द्विरूपकोशसङ्ग्रहस्य प्रकाशनं कथं भवेत् एनिवे यू विल् टेक् फोटोग्राफ् परन्तु तेन पर्याप्तं न भवति I request the director, you arrange a talk on Dhirupa Kosha. Talk can be recorded. Recorded talk can be published on the YouTube. Pashyanti Vrata, Vilakshana Vrata, Janaha Yodho, Pashyanti Anantram Kepina Pashyanti. So Dhirupa Kosha Sangra Vishyate, Avasham Shrotru Vichyanti. So entire world is now waiting for us. Kumartham Edat Kathiyam Ekutte, technology has changed. Mudrana Yodhi Mudranam Kritam. Pranta Mudrana Yodha Gataha Ekam. Now we have to change our style because the relevance of Sanskrit Academy in 1954, relevance of Sanskrit Academy in 2020 is totally different. Tadanim Ashtadasha Sanskrita Vishwavidyalayaha Nasan. Ashtadasha Sanskrita Vishwavidyalayaha Tadanim Nasan. So only one or two Sanskrit universities. Today we have 18 Sanskrit universities. పూర్వం ప్రకాశన సంస్థానం జరగను పబ్లిక్ పబ్లిషర్స్ ఆఫ్ సంస్కృత్ స్కాలర్స్ సంస్కృత్ బుక్స్ నౌ ఎన్ నంబర్ ఆఫ్ సంస్కృత్ పబ్లికేషన్స్ ఇన్ ఢిల్లీ అండ్ వారాణసి యూ నీడ్ నాట్ వరీ అబౌట్ పబ్లికేషన్ యూ జస్ట్ ఇన్వెస్ట్ దే విల్ పబ్లిష్ ఫర్ యూ దేర్ఫోర్ అవర్ వర్క్ ఈస్ నౌ డిఫరెంట్ వీ వాంట్ టు గో అహెడ్ విత్ అదర్స్ సంస్కృత విశ్వవిద్యాలయ యత్ కార్యం కర్తుం న శక్నువంతి ప్రకాశన సంస్థాః యత్ కార్యం న శక్నువంతి తాదృశం కార్యం అస్మాభిః కరణీయం సో దాట్ ఈస్ మై వెరీ ఆల్వేస్ అతః यद्यपि संस्कृत अकाडम्याः प्रकाशनविषये इयं चर्चागोष्ठी वर्तते परन्तु मम दायित्वं कीलकोपन्यासकस्य दायित्वं किमस्ति इत्युक्ते कश्चन ग्रन्थस्य वैशिष्ट्यम् अहं प्रकाशयामि इति तु सत्यं तत् करणीयं मम कार्यं परन्तु तदपेक्षया अस्माभिः ओवराल् एकं व्यू एण्ड् ओवराल् पर्सेप्शन् वाट् वि केन् डु वाट् मस्ट् डु इति विषयः अपि अत्यन्तं प्रधानः इति मया चिन्तितं तद्दृष्ट्या भवतां पुरस्तात् एते विषयाः मया उपस्थापिताः अहम् अधिकं कार्यं न स्वीकरोमि इदानीं प्रिण्ट् आन् डिमाण्ड् एव आगतः अस्ति प्रिण्ट् आन् डिमाण्ड् अपेक्षानुसारं प्रकाशनानि भवन्ति मुद्रणं भवति तस्मात् तद्दृष्ट्या अस्माभिः इदानीं प्रकाशनपद्धतिः प्रकाशनरीतिः परिवर्तनीया वी डिड् नाट् पब्लिश् एण्ड् कीप् इन् अवर् स्टोर् इट्स् वेस्ट् आफ् मनी
you can go for publication as and when one. अद्य पुस्तक अपेक्षा गिव ऑर्डर्स टुमारो मॉर्निंग यू विल गेट द बुक तथा काल आगता अस्ति सो वी शुड फाइंड द बेस संस्कृत अकाडम्याः इदानीमपि इतोप्यधिकं पूर्वापेक्षया अधिकम् एव डिमाण्ड् अस्ति इति अहं चिन्तयामि पूर्वं भिन्नरीत्या आसीत् अधुना भिन्नरीत्या वर्तते संस्कृत अकाडमी संस्था भारते राष्ट्रियसंस्कृतसंस्था अस्ति केवलं चत्वारः चतस्रः शोधसंस्थाः सन्ति अत्र एका विशिष्टा शोधसंस्था हैदराबाद् नगरे वर्तते राष्ट्रियसंस्कृतानां संस्थानमपि बहु इच्छति एतस्याः संस्थायाः अभिवृद्धिः स्यात् आचार्य नीलकण्ठमहोदयाः अत्रत्यः रामचन्द्रमहोदयानां शिष्यप्रवराः तेषां परम्परायां सद्तु पुरस्करणं कर्तव्यं तेषां तादृशपरम्परायां ते वर्तन्ते तत्र युवानः अन्येपि तेषां शिष्याः अपि सन्ति तद्बलेन एतत् कार्यं तेषाम् अत्यन्तं सुलभं तेषां कार्यकाले संस्थायाः इतोपि विकासः भूयात् इति आशंसमानः अस्मम् वचनात् विरमामि धन्यवादः धन्याः वयं भवतां भाषणेन तत्र भवद्भिः अनेके अंशाः ये इदानीम् अस्माभिः कर्तव्याः वर्तन्ते भवद्भिः उक्ताः इदानीं तत्र महाकवीनां लघुग्रन्थमालाः एतावत्पर्यन्तं संस्कृत अकादम्यपण्डितराजजगन्नाथस्य नीलकण्ठदीक्षितस्य एवं क्षेमेन्द्रस्य लघुग्रन्थमालाः वर्तन्ते इतः परमपि महाकवीनां केषाञ्चन लघुग्रन्थानां यदि अत्र मुद्रापणं भवति तर्हि समीचीनं भवति इति भवति तत्र मुद्रापितमस्ति पुल्लल श्रीरामचन्द्रवर्याणां लघुग्रन्थमाला अपि अस्ति तर्हि इतः पूर्वं मुद्रापितम् इतः परम् एकवारं यदि मुद्रापयामः तर्हि समीचीनं भवति एवं तस्मिन् विषये अस्माकं प्रयासः चलत्येव धन्या वयं तदनन्तरम् अन्यः काकान् विरूपकोश काकान् विरूपकोश अण्ड् सच् बुक्स् अण्ड् सच् बुक्स् सर् तदर्थम् अपि वयं सर्वथा प्रयत्नं कुर्वाणः स्मः तस्य विषये भवतां तु सहकारः अपेक्ष्यते सर्वथा भवन्तः जानन्ति तदनन्तरम् अनुवादग्रन्थानाम् इदानीं तारकम् इति कश्चन महाकाव्यम् अस्माभिः मुद्राप्यते तत्र केवलं संस्कृतव्याख्या आसीत् इदानीं तत् काव्यम् आङ्ग्लभाषा आङ्ग्ल अनुवादेन सह वयं प्रकाशयामः मुद्रापणं कुर्मः एवञ्च अनुवादग्रन्थानां विषये अपि वयं किञ्चित् कर्तुम् इच्छामः तदनन्तरं मेथडालजि विषये परिशोधनकार्येषु इदानीन्तनकालीन छात्राणां कृते तत्र किञ्चित् परिवर्तनम् आवश्यकम् अस्ति तद्विषये अपि महानुभावानां पण्डितानाम् आदेशानुसारम् अग्रे गन्तुं वयं सिद्धाः तदनन्तरं च प्रिण्ट् आन् डिमाण्ड् ई बुक्स् एवम् एतादृशानां विषये अपि इतःपूर्वमेव वर्षद्वयात् पूर्वं एतैः माधवन् महोदयैः अत्र सूचितमासीत् वै डु यु वेट् फर् प्रिण्टिङ्ग् बुक्स् यु शुड् ट्रै टु हाव् ई बुक्स् ई जर्नल्स् तस्मिन् विषये अपि वयं सर्वे प्रयत्नं कुर्मः तदर्थं ग्रन्थानां केवलं संस्कृत अकादम्यां ये वर्तन्ते डिप्यूटि डैरेक्टर्स् एवञ्च रिसर्च् असिस्टेण्ट् एवं डैरेक्टर् एते एव करिष्यन्ति ते एव कुर्युः इति तथा भवद्भिः सर्वैः अत्र युवानः वर्तन्ते तथा चिन्ता न कार्य यदि भवन्तः यं कञ्चन ग्रन्थम् एडिट् कृत्वा आनयन्ति चेत् वयं अकादमी पक्षतः पब्लिश् कर्तुं सिद्धाः तस्मात् भवतः सर्वान् वदाम्यहं तदर्थं भवन्तः सर्वे युवानः सर्वे प्रयत्नं कुर्वन्तु इति धन्यवादाः वर्कडिमहोदयाः धन्योऽस्मि